गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमद साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृदाशे प्रापूरयः मुरळिगां यमुनावनान्ते गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमद साधयितुं प्रवृत्ता सान्द्रेण चान्द्रमहसा शिशिरीकृदाशे प्रापूरयो मुरळिकां यमुनावनान्ते सम्मूर्च्छनाभिः सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तराळं त्वद् वेणुनादम् उपकर्ण्य विभो त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यस्तत्तादृशं कमपि चित्तविमोहमाभुः सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तराळं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यस्तत्तादृशं कमपि चित्तविमोहमाभुः ताः गेह कृत्य निरताः तनयप्रसक्ताः कान्तः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहिताः ते कान्तारदेशमयि कान्ततनो समेताः तागेह कृत्य निरदातनयप्रसक्ता कान्तोपसेवनपराश्च सरोरुहाक्ष्या सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेता काश्चित् निज अङ्गपरिभूषणम् आददान वेणुप्रणादम् उपकर्ण्य कृत अर्धभूषाः वेणुप्रणादमुपकर्ण्यकृतार्धभूषा त्वाम् आगता ननु तदा एव विभूषिताभ्यः ताः एव रुरुचिरे तव लोचनाय काश्चित् निजाङ्गपरिभूषणम् आददान वेणुप्रणादमुपकर्ण्यकृतार्धभूषा त्वामागता ननु तदैव विभूषिताभ्यः ता एव संरुरुचिरे तव लोचनाय हारं निदम्बभुवि काचन धारयन्ती काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वम् आत्मजगनस्य मुकुन्दतुभ्यं हारित्वमात्मजगनस्य मुकुन्दतुभ्यं व्यक्तं
बभाष इव मुग्धमुगी विशेषाद् हारं निदम्बभुवि काजन धारयन्ती काञ्चीं च कण्डभुवि देवसमागता त्वाम् हारित्वमात्मजगनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुगी विशेषात्। काचिद् कुजे पुनः असज्जितकञ्चुलीका व्यामोहतः परवधूभिः अलक्ष्यमाणा त्वाम् आययौ निरुपम प्रणय अधिभार निरुपम प्रणयाधिभार राज्याभिषेक विदये कलशीधरा इव कलशीधरेव काचित् कुजे पुनरसज्जितकञ्चुलीका व्यामोहदा परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपम प्रणयाधिभारा राज्याभिषेक विदये कलशीधरेव काश्चिद् गृहाद् किल निरेदुम् अपारयन्त्या त्वामेव देव हृदये सुदृढं विभाव्य देहं विधूय परचिद् सुखरूपम् एकं परचित्सुखरूपमेकं त्वामाविशन् परमिमा ननु धन्यधन्याः काश्चित् गृहात् किल निरेतुमपारयन्त्या त्वामेव देव हृदये सुदृढं विभाव्या देहं विधूय परचित्सुखरूपमेकं त्वामाविशन् परमिमा ननु धन्यधन्या जारात्मना न परमात्मदया स्मरन्त्यः नार्यः गदाः परमहंसगतिं क्षणेन तं त्वां प्रकाशपरम् प्रकाशपरमात्मतनुं कथञ्चित् चित्ते वहन् अमृतम् अश्रमम् अश्नुवीय वहन्नमृतमश्रममश्नुवीय जारात्मना न परमात्मदया स्मरन्त्यो नार्यो गदा परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय अभ्यागदाभिरभिदो व्रजसुन्दरीभिः मुग्धस्मित आर्द्रवदनः मुग्धस्मितार्द्रवदन करुणावलोकी निस्सीमकान्तिजलधिः त्वम् अवेक्ष्यमाणः निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवनेश रोगान् अभ्यागदाभिरभिदो व्रजसुन्दरीभिः मुग्धस्मितार्द्रवदन करुणावलोके निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवनेश रोगान्